वैदिकमङ्गलाचरणम्। ॐ यज्जाग्रतो दूरमुदैति देवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु। ॐ श्री परमात्मने नमः। अथ 18 श्लोकी गीतापाठः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव श्रीभगवानुवाच कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि कर्मणैव हि संसिद्धिम् आस्थिता जनसादया लोकसङ्ग्रहमेवापि संविष्यन् कर्तुमर्हसि एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुषि कुरु सर्वैव तत्त्वात्मं पूर्वैः पूर्वतरं कृतं ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते नास्य पापेन पद्मपत्रमिवाम्भसा आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं सर्वोऽपि परमो मतः मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव तस्मात् सर्वेषु कालेषु मामनुस्मर्युध्य च मय्यर्पितमनो बुद्धिर्मामे वैश्यस्य संशयम्।